अग्निरे पुरोहितम् यज्ञस्य देवमृत्विजम् होदारम् रत्नधातमम् अग्निः पूर्वेभिर्षिभिरेड्यो नूतनैरुता स देवाङ्गेह वक्षति अग्निना रयिमस्मत्पोषमेव दिवे दिवे यशसम् वीरवत्तमम् अग्नेयम् यज्ञवध्वरम् विश्वतः परिभूरसि स यद्देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रस्रवस्तमः देवो देवेभिरागवत् यदङ्गदासुषे त्वमग्ने भद्रम् करिष्यसि तदेतत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तद्धिया भयम् नमो भरम् दयेमसि राजन्तमध्वराणाम् गोपामृतस्य दीदीविम् वर्धमानम् स्वेदमे स नः पितेव सूनवेग्ने सूपायनो भव स च स्वानः स्वस्तये